नमः ओं देवाय नमः ओं केशवाय नमः ओं मधुसूदनाय नमः ओं अमृताय नमः ओं माधवाय नमः ओं श्रीकृष्णाय नमः ओं श्रीहरजे नमः ओं ज्ञानपञ्जराय नमः ओं श्रीवत्सवक्षसे नमः ओं सर्वेशाय नमः ओं गोपालाय नमः ओं पुरुषोत्तमाय नमः ओं गोपीश्वराय नमः ओं परञ्ज्योतिषे नमः ओं वैकुण्ठपतये नमः ओं अव्ययाय नमः ओं सुधातरवे नमः ओं यादवेन्द्राय नमः ओं नित्ययौवनरूपपते नमः ओं चतुर्वेदात्मकाय नमः ओं विष्णवे नमः ओं अच्युताय नमः ओं पद्मिनीप्रियाय नमः ओं धरापतये नमः ओं सुरपतये नमः ओं निर्मलाय नमः ओं देवपूजिताय नमः ओं चतुर्भुजाय नमः ओं त्रिधाम्ने नमः ओं त्रिगुणाश्रयाय नमः ओं निर्विकल्पाय नमः ओं निष्कलङ्काय नमः ओं निरान्तकाय नमः ओं निरञ्जनाय नमः ओं निराभासाय नमः ओं सत्यतृप्ताय नमः ओं निरुपद्रवाय नमः ओं निर्गुणाय नमः ओं गदाधराय नमः ओं शार्ङ्गपाणये नमः ओं नन्दगणे नमः ओं शङ्खधारकाय नमः ओं अनेकमूर्तये नमः ओं अव्यक्ताय नमः ओं कटिहस्ताय नमः ओं वरप्रदाय नमः ओं अनेकात्मने नमः ओं दीनबन्धवे नमः ओं आर्तलोकाभयप्रदाय नमः ओं आकाशराजवरदाय नमः ओं योगिहृत्पद्ममन्दिराय नमः ओं दामोदराय नमः ओं करुणाकराय नमः ओं जगत्पालाय नमः ओं पापघ्नाय नमः ओं भक्तवत्सलाय नमः ओं त्रिविक्रमाय नमः ओं शिंशुमाराय नमः ओं जटामकुटशोभिताय नमः ओं शङ्खमध्योल्लसन्मञ्जुकिङ्किण्याध्यकरण्डकाय नमः ओं नीलमेघश्यामतरवे नमः ओं बिल्वपत्रार्चनप्रियाय नमः ओं जगद्व्यापिने नमः ओं जगत्कर्त्रे नमः ओं जगत्साक्षिणे नमः ओं जगत्पतये नमः ओं चिन्तितार्थप्रदायकाय नमः ओं जिष्णवे नमः ओं दाशार्हाय नमः ओं दशरूपपते नमः ओं देवकीनन्दनाय नमः ओं शौरजे नमः ओं हयग्रीवाय नमः ओं कन्याश्रवणतारेज्याय नमः ओं पीताम्बरधराय नमः ओं अनघाय नमः ओं वनमालिने नमः ओं पद्मनाभाय नमः ओं मृगयासक्तमानसाय नमः ओं अश्वारूढाय नमः ओं खड्गधारिणे नमः ओं धनार्जनसमुत्सुकाय नमः ओं लक्ष्मी नमः ओं नित्यपुष्टाजी नमः ओं मङ्गलप्रदाजी नमः ओं सर्वेश्वरजकारणाजी नमः। धूपमाघ्रापयामि वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुरञ्जितः आघ्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। लक्ष्मी पद्मावती समेत वेङ्कटेशं वयं दूर्वामः दिव्यपरिमलधूपमाघ्रापयामि साक्षितप्रत्यक्षं दर्शयामि धूपदीपान्तां दर्पयामि यदा भागतः नैवेद्यं निवेदयामि। ఓం ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसाः फलं मनोरथफलं जीवपुत्रप्रवर्धनं यस्मात् तस्मात् शिवं मेच्छा अतः शान्तिं प्रयच्छ मे। लक्ष्मी पद्मावती समेत वेङ्कटेश्वरस्वामिने नमः। नारिकेळसहित विविध अमृतफलं निवेदयामि। श्रियः कल्याण निधये निधयेऽग्निनां श्रीगणनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरेवदाचार्य पुरोगमैः सर्वैश्वपूर्वैराजायै तत्रुधायास्तु मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम्। ఏడుకొండలవాడ వెంకరమణ గోవింద గో లక్ష్మీ వెంకరమణ గోవింద గోవింద. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्री महावेंकटेश्वर स्वामिने नमः। तो पादारविन्दयो यदाशक्ति सुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि। सर्व।